कर्मण्य कर्म यः पश्येद अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सयुक्तः कृत्स्न कर्मकृत्। कर्म तत्त्वज्ञानवर्धकाः प्रीतिवृत्तिप्रवर्तकाः ऐवार्तावलिवीक्षकाः। संस्कृते संसारे पौनः पुण्येन ज्ञानलवम् उज्ज्वालयितु कामाः वयं पुनरपि समागताः। अहमेष नमामि नारायणदत्तमिश्रः सर्वान्। अहं च गवीषद्विवेदी अपि स्तौमि सकलान्। प्रियदर्शकाः, ज्ञातमस्ति भवद्भिः यत् कृत्स्न कर्म कृदेव जनः बुद्धिमान् प्रोच्यते इति। अथ तादृशं बुद्धिमन्तं जनं सम्मिल्य तु मूर्खः अपि सफलबुद्धिः जायते। उचितम् उक्तम्। वस्तुतः अज्ञः जनः अपि विज्ञः संगत्या जायते इति अस्ति विदितं तथ्यम्। एतदेव विदितं तथ्यं सुविदितं विधातुं प्रस्तुमः साम्प्रतम् एतत् क्रमिकं सुभाषितम्। काचः काञ्चन संसर्गात् धत्ते मारकतीं द्युतिम् तथा सत्सन्निधानेन मूर्खो याति प्रवीणताम्। स्वर्ण का साथ पाकर कांच भी मरकत मणि जैसा सुशोभित हो उठता है, वैसे ही अच्छी संगति पाकर मूर्ख भी चतुर हो जाता है। Just as glass becomes as beautiful as emerald when in the company of gold, similarly a fool also becomes clever when in good company. संगतेः वैशिष्ट्यं ज्ञात्वा संस्कृत संगतिम् इतोपि साधयितु कामाः वयं सम्प्रति अग्रेसरामः। वार्तावल्याम् अग्रिमा प्रस्तुतिः तु अस्ति प्रवाहि वार्ताभिधेया। तर्हि कुतः विलम्बः? जानीमः अधुना साप्ताहिकीः एताः संक्षिप्तीकृताः प्रवाहि वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अथ न्यूजीलैण्ड देशस्य प्रधानमन्त्रिणः क्रिस्टोफर लक्सन इत्येतस्य च मिथः रक्षा सहयोगसम्बद्धे सहमतिपत्रे हस्ताक्षरं जातम्। उभाभ्यां नेतृभ्याम् आतङ्कवादं विरुध्य युद्धम् अनारतं प्रवर्तितुं समाह्वानं विहितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना तावत् मुक्त सुरक्षित समृद्धस्य हिन्द प्रशान्त क्षेत्रस्य पक्षः अपि ख्यापितः। राष्ट्रपति पदासीना द्रौपदी मुर्मु रामनाथ गोयनोत्कृष्ट पत्रकारिता पुरस्कार प्रदानावसरे नैतिक पत्रकारदायित्वानाम् आह्वानं विधाय उक्तवती यत् समृद्ध लोकतन्त्राय स्वतन्त्र निष्पक्ष पत्रकारिता आवश्यकी। राष्ट्रपतिना कथितं यत् नागरिकाः सकलविध सूचनाः यदि नैव प्राप्नुयुः तर्हि लोकतान्त्रिक प्रक्रियाः नैजार्थतः दूरी भवेयुः इति। उपराष्ट्रपति राज्यसभा अध्यक्षः च जगदीप धनखड़वर्यः निःशुल्क सौविध्य प्रदानपरं राजनीतिगतम् उद्घोष व्यवहारम् अभिलक्ष्य सगाम्भीर्यम् उक्तवान् यत् संसत् तावत् निःशुल्क सौविध्य प्रदानपरके विषये राष्ट्रिय नीतिं प्रवर्तयेत् इति। केन्द्रीय गृहमन्त्री अमित शाहः राज्यसभायां देशस्य अन्तर्वर्ति सुरक्षां विशेषतः जम्मू कश्मीरे आतङ्कवादोन्मूलनपरां रणनीतिं विकासकार्याणि च विशदितवान्। नासा इति संस्थायाः अथ भारतमूलायाः च अन्तरिक्षयात्रिण्याः सुनीता विलियम्स् इत्येतस्याः अथ बुच विल्मोर् इत्येतस्य च 9 मासाधिकावधेः पश्चात् वैश्विकान्तरिक्षस्थानकात् प्रत्यागमनम् अभवत्। स्पेस एक्स ड्रैगन कैप्सूल् इत्येतेन हि पृथ्वीं प्रति तौ विशेषतः आनीतौ। सुनीता विलियम्स् इत्येतस्याः सुरक्षितरीत्या प्रत्यागमनेन गुजरातराज्यस्य मेहसाणा जनपदस्थे तदीये पैतृके ग्रामे प्रसन्नतायाः वातावरणम् अभिलक्षितम्। जगतः सर्वतः व्यस्ततमेषु विमानपत्तनेषु एकतमं लण्डन नगरस्थं हीथ्रो इत्याख्यं विमानपत्तनम् 18 होरावधिकव्यवधानानन्तरं पुनरपि प्रयोगपरं संवृत्तम्। विद्युत् सम्बद्ध समस्या कारणात् विमानपत्तनमेतदवधिं यावत् पिहितमासीत्। भारतस्य लोकसेवा प्रसारकस्य अर्थात् प्रसार भारत्याः अथ DFB पोकाल् इत्येतस्य जर्मनी पदकन्दुकक्षेप संघस्य च मध्ये सन्धिविशेषः जातः। साम्प्रतं सम्बद्ध पदकन्दुकप्रतियोगितानां प्रसारणं GD स्पोर्ट्स् वाहिनीतः अथ वेव्स् इत्यध्यन्तर्जालफलकतः साक्षात् जायेत।
वाक्यपदीयम् इत्याख्यस्य प्रसिद्धव्याकरणदर्शनग्रन्थस्य पदकाण्डमाधृत्य 10 दिवसीयायाः कार्यशालायाः आयोजनं दिल्ली विश्वविद्यालयस्य संस्कृतविभागे सञ्जातम्। भारतीय दार्शनिकानुसन्धानपरिषदः संयुक्ततत्त्वावधाने समायोजितायां कार्यशालायां व्याकरणदर्शनस्य प्रासङ्गिकताविषयः विशिष्य विचारितं गतः। हरिद्वारे केन्द्रीय संस्कृत विश्वविद्यालयस्य पतञ्जलि विश्वविद्यालयस्य च संयुक्तोपक्रमे 4 दिवसीयं 62तमम् अखिल भारतीय शास्त्र स्पर्धा समायोजनं सम्पन्नम्। एतस्मिन् 4 दिवसीये समायोजन विशेषे शास्त्रार्थ समायोजनस्य वैभवं संस्कृत्यनुरागिभिः साक्षात् कृतम्। ज्ञाताः प्रवाहि वार्ताः सर्वैः एवम् एव संस्कृत प्रवाहः संसरेत् नाम नूनं सर्वत्र संसरेत् गंगा सलिल प्रवाह साम्यस्य स्वस्मिन् समावेशकः संस्कृत प्रवाहः एषः। गंगा सलिल प्रवाह परेण भवदीय वचनेन तु स्मृतं मया साक्षात् संगमस्थलम्। उचितस्थले स्मृतं संगमस्थलं गवीश। यतः वृत्तप्रस्तुतिक्रमे अस्मदीया सहयोगिनी लता वसिष्ठः आचिरादेव साक्षात् संगमस्थलं सम्प्राप्य संस्कृत प्रवाह संवर्धिकायाः संस्कृत गंगायाः वैशिष्ट्य विषयं ज्ञातवती। तर्हि पश्यामः तत्सम्बद्धाम् एव वृत्त प्रस्तुतिम् एताम्। सकल ज्ञान समन्वितं संस्कृतम् एव हि अस्ति वस्तुतः संस्कृतिः भारतस्य। एतस्याः एव संस्कृतेः प्रचार प्रसाराय संगमस्थले प्रयागराजे सगौरवं ससक्रियं साध्येयं सन्ततं च सञ्चाल्यमानमस्ति संस्कृत गंगाख्यं प्रथितम् एकं संस्कृत संस्थानम्। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी इति धिया 1920तमे वर्षे सर्वज्ञभूषणद्वारा स्थापितम् एतत् संस्कृतसंस्थानं संस्कृताय संस्कृतछात्रेभ्यः अथ संस्कृतप्रेमिभ्यः अस्ति पूर्णतया समर्पितम्। मुख्यतया संस्कृत प्रतियोगि परीक्षाणां सज्जतायै समर्पितेन एतेन संस्थानेन साक्षात् अन्तर्जाल इति माध्यमद्वयेनापि अनुदिनं संस्कृतेन सम्बद्धाः विविध पाठ्यक्रमाः विभिन्नाः कक्षाः रोचकरीत्या सञ्चाल्यन्ते, यत्र देशविदेशतः छात्राः संस्कृतप्रेमिणः च सोत्साहम् उपस्थिताः भूत्वा विविध क्षेत्रेषु लाभान्विताः जायमानाः सन्ति। साम्प्रतं यावत् देशे समये समये आयोज्यमानानां प्रतियोगि परीक्षाणां कृते संस्थानेन एतेन संस्कृत पाठ्यक्रम सम्बद्धानि विषयवस्तूनि प्रापितानि सन्ति, येन इदानीं यावत् प्रायः 5000 छात्राः विभिन्नासु प्रतियोगि परीक्षासु सफलतां प्राप्य सोत्साहं संस्कृतकार्यं समाचरन्तः सन्ति। अहम् अत्र सम्पूर्ण यथा तथा परीक्षा अस्ति तर्हि अहं परीक्षा दास्यामि। गुरुमहोदयस्य निर्देशनेन अहम् अत्र निःशुल्कमेव तिष्ठामि, अत्र निःशुल्कमेव पठामि। अहं TGT PGT कृते UP अपि यस्मिन् प्रदेशे अपि आगमिष्यति TGT PGT तर्हि अहं सज्जतां करोमि। एकत्र संस्थाने निर्मितः छात्रावासः छात्राणां निवास समस्यां समाप्य अध्ययनं प्रति एकाग्रं करोति। तत्रैव मौनकुटीरः, आकर्षकः पुस्तकालयः च तेषु अध्ययनानुशासनाभ्यासं प्रति इतोपि रुचिं जागरयति। यदा अहम् अत्र आगतवान् अहं संस्कृतभाषा सम्यक् रूपेण न ज्ञातवान्, किन्तु अत्र आगत्य गुरुजी महाभागस्य प्रसादेन इदानीं किञ्चित् अवश्यमेव वक्तुं शक्नोमि। अत्र आगत्य कोऽपि
जनाः यदि आगतवान् तर्हि सफलतां लब्ध्वा गतवान्। अत्र लेखनसम्बन्धानि बहूनि कार्याणि मया ज्ञातानि, यथा कथं रूपकार्यं भवति, कथं स्रोतसङ्कलनं भवति इत्यादयः। संस्कृत गंगा शिक्षा समिति द्वारा नियमित रूपेण संचाल्यमानैः संस्कृतं प्रति जागरूकता वर्धन परकैः नाटक गीत लघु चलचित्र सम्मेलनादिभिः न केवलं देशे प्रत्युत सम्पूर्णे अपि विश्वे संस्कृत गंगा प्रवाहः प्रकर्षेण प्रवहति इति अस्ति संस्कृत प्रेमिभ्यः सहर्ष प्रकर्षप्रदं वृत्तम्। उपह्वरे गिरीणां संगमे च नदीनां धिया विप्रो अजायत। प्राचीनकालतः एव नदीनां संगमे अध्ययनाध्यापनस्य प्रक्रिया प्रचलति स्म। एषा एव प्रक्रिया साम्प्रतं संस्कृत गंगा इति संस्था द्वारा अत्र प्रयागराजे तीर्थराजे प्रचल्यमाना अस्ति। छायांकनकारेण सौरभ शुक्लेन सह इयमहं लता वसिष्ठः। वार्तावली वृत्तं डीडी न्यूज़। संस्कृत गंगाम् आश्रित्य परीक्षात्मकीं ज्ञानगंगाम् अवगाह्य सम्प्रतिक्रमः वार्तावल्यां त्रिज्या प्रभागीयायाः संवादप्रस्तुतेः। संवादः च तावत् एतस्मिन् क्रमे अस्ति। अधुना एव ख्यापितस्य संस्कृत गंगा संस्थानस्य संस्थापकस्य। एषः च संस्कृतभाषा प्रचारकः किं च संस्कृत नवोद्यमी अस्ति सर्वज्ञभूषणः। आयान्तु अवलोकयामः संवादम् एतम्। वार्तावली कार्यक्रमे अद्य विशिष्ट संवादाय अस्माभिः सह उपस्थितः अस्ति संस्कृत गंगा इति प्रसिद्ध संस्थायाः प्रमुखः श्री सर्वज्ञ भूषणवर्यः। नमस्कारः महोदय। वार्तावली कार्यक्रमे भवतः हार्दिकं स्वागतं करोमि। धन्यवादः। भवान् अनेकशः छात्रान् अत्र पाठयति। भवतः संस्कृतपरा एषा जीवनयात्रा कथं समारब्धा? चित्रकूट जनपदे मम जन्म अभवत्। इतः प्रयागराजतः 60 किलोमीटर दूरमस्ति चित्रकूट जनपदः। तत्र अस्माकं जन्मभूमिः। अध्ययन अध्यापनम् अस्माकं काशी हिंदी विश्वविद्यालये अभवत्। ग्रामस्य प्राथमिकी शिक्षा अस्ति, सा तु ग्रामे एव अभवत्, किन्तु अनन्तरं वयं काशीं गत्वा तत्र अध्ययनं कृतवन्तः। इदानीम् अस्माकं कर्मभूमिः प्रयागराजः अस्ति। प्रयागराजे इदानीं अहं कार्यं करोमि। 11-20सहस्रतमे वर्षे 2011 तदा आरभ्य वयं संस्कृतगङ्गायाः कल्पनां कृतवन्तः। पूर्वम् एतस्य नाम विशिष्ट संस्कृत अध्ययन केन्द्रम् आसीत्, किन्तु इदानीम् अनन्तरं वयं परिवर्त्य, यतोहि गङ्गातटे अस्ति, भवती दृष्टवती स्यात्, गङ्गातटे वर्तते, अतः गङ्गां दृष्ट्वा अस्माकं पार्श्वे संस्कृतम् आसीत्, पुरतः गङ्गा आसीत्, अतः द्वयोः नाम मेलयित्वा वयं संस्कृतगङ्गा इति कृतवन्तः। अस्तु, तर्हि अत्र संस्कृत गंगायाः गंगातटे संस्कृत गंगा संस्थायाः निर्माणं भवता कथं कदा च चिन्तितम्? 2010 वर्षे अहं सर्वकारीय उद्योगे आगतवान्। नाम प्रवक्तारूपेण प्रवक्तृपदे अहं कार्यम् आरब्धवान्। GIC बर्गर् चित्रकूटे अस्ति। तत्रैव अहम् अध्ययनमपि कृतवान्, अध्यापनमपि तथा एव आरब्धं कृतवान्। 8 वर्षाणि अहम् अध्यापनकार्ये संलग्नः आसम् राजकीय इंटर कॉलेज बर्गड़ चित्रकूट मध्ये। तदानीमेव मया अनुभूतम् अत्र केवलं इंटर पर्यन्तमेव छात्राः संस्कृतं पठन्ति, अग्रे गत्वा पुनः ते संस्कृतं न पठन्ति, अथवा संस्कृत क्षेत्रे अस्माकं रोजगार व्यवस्था का अस्ति, अहम् उद्योगं कथं प्राप्स्यामि, अस्माकं कैरियर कीदृशं भवेत् इति छात्राणां नाम समस्या भवति स्म। तदानीं मया अनुभूतम् एका तादृशी संस्था भवेत् अस्माकं भारते, यः समग्र भारते प्रतियोगी परीक्षाः याः भवन्ति सर्वासां कृते पाठ्यसामग्री निर्माणम्, अनन्तरं तेषाम् आन्लैन् आफ्लैन् द्वारा तेषां कृते शिक्षणं, विशेषतया TGT, PGT, UGC अथवा असिस्टेण्ट् प्रोफेसर् इत्यादि याः परीक्षाः भवन्ति संस्कृत प्रतियोगी परीक्षाः, तासां परीक्षाणां कृते तादृशी व्यवस्था न आसीत्। अतः मया अनुभूतम् एका तादृशी संस्था भवेत् ये प्रतियोगी छात्राणां कृते तेषां तस्य संस्थायाः समर्पणं भवेत्। तर्हि संस्कृतगङ्गायाः
नाम गङ्गायाः उत्पत्ति एवं वक्तुं शक्यते। संस्कृतगङ्गायाः उत्पत्तिक्रमः एषः एव। अस्तु अस्तु तर्हि तत्र एकः अन्यः अपि मम प्रश्नः अस्ति यत् अत्र संस्कृतसंस्थाद्वारा केवलं पठनपाठनमेव प्रचलति अथ किमपि अन्यदपि कार्यं प्रचलति इतः संस्थाद्वारा? न, अध्ययनाध्यापनमेव मुख्यं कार्यम्। आन्लैन् द्वारा अपि अध्यापनं भवति, आफ्लैन् द्वारा अपि भवति। एकम् इतोपि अस्ति, ये आर्थिकरूपेण तथा सबलाः छात्राः न सन्ति संस्कृतक्षेत्रे, तेषां कृते आवासव्यवस्था अपि भोजनव्यवस्था अपि अध्ययन अध्यापनं तु भवति एव। एकम् अस्माभिः संस्कृतगङ्गागुरुकुलमपि स्थापितं सद्यः एव। गुरुकुले 25 छात्राणां कृते आवासव्यवस्था, भोजनव्यवस्था, आन्लैन् आफ्लैन् इत्यादि सर्वैः व्यवस्था भवति। महिलानां कृते इदानीं वयं भाटकरूपेण स्वीकृतवन्तः बहिः, तासां कृते अपि व्यवस्था इदानीम् आरब्धा, किन्तु बृहद् व्यवस्था नास्ति। अधिकाधिकं 50 छात्राः वयं अत्र स्थाप्यन्ते अस्माभिः। तर्हि अन्तर्जालमाध्यमेन अनेके छात्राः अत्र संयुक्ताः भवन्ति। सत्यम्, अस्माकं संस्कृतगङ्गा यूट्यूब् मध्ये 12 लक्ष छात्राः इदानीं सन्ति। अनन्तरं संस्कृतगङ्गा ऐप् द्वारा अपि अस्माभिः आन्लैन् शिक्षणं क्रियते। ऐप् मध्ये अपि 50K अर्थात् 50,000 छात्राः युक्ताः सन्ति, ये विविधपरीक्षायां संलग्नाः सन्ति। UP-TET, C-TET अथवा TGT, PGT, UGC, असिस्टेण्ट् प्रोफेसर् अथवा MP, राजस्थानं, देहली, DSSB, समग्र भारते या कापि परीक्षा भवति, प्रतियोगी सम्बन्धी परीक्षा, संस्कृत सम्बन्धी प्रतियोगी परीक्षा भवति, तासां सर्वासां परीक्षाणां कृते अस्माभिः पाठ्यसामग्री अपि निर्माणं क्रियते। आन्लैन् अपि पाठ्यते, आफ्लैन् अपि कदाचित् पाठ्यते। ये प्रतियोगी परीक्षां न लिखन्ति चिन्तयतु, किन्तु गीतां पठितुम् इच्छन्ति, रामायणं पठितुम् इच्छन्ति, अथवा तेषां संस्कृते प्रीतिः अस्ति, किन्तु संस्कृतप्रीतिवन्तः जनाः केचन भवन्ति, विदेशेषु अपि भवन्ति, तर्हि ते अपि यूट्यूब् द्वारा अथवा व्यक्तिगत आन्लैन् माध्यमेन अपि तेषां कृते विशेषतया गीता अध्यापनम्। अस्तु महोदय, तर्हि भवतः संस्थायाः भावियोजनाः काः सन्ति? अध्यापनकाले मया अनुभूतं केवलं प्रतियोगी परीक्षानिमित्तं छात्राः संलग्नाः न सन्ति। वस्तुतः छात्राणां ये पितरः सन्ति अथवा पितामहाः सन्ति, ये बुजुर्गजनाः ग्रामे भवन्ति, तेषां कृते अपि संस्कृतम् आवश्यकं। बहवः तादृशाः भवन्ति, संस्कृते एव आयुर्वेदग्रन्थाः भवन्ति, खलु संस्कृते एव योगग्रन्थाः भवन्ति। अतः अस्माकं भावियोजना अस्ति, कथम् आयुर्वेद, संस्कृते चरकसंहिता, अष्टाङ्गहृदयं यादृशाः ग्रन्थाः किञ्चित् दैनन्दिन उपयोगिग्रन्थाः सन्ति, तेषाम् अध्यापनयोजना अस्माकं मध्ये अस्माकं चिन्तने अस्ति कि अहं समग्रम् आयुर्वेदं न, किन्तु जीवनस्य कृते यद् उपयोगिशास्त्राणि यथा पञ्चतन्त्रम् अस्ति, हितोपदेशः अस्ति, नीतिशतकम् अस्ति, चरकसंहिता अस्ति, अष्टाङ्गहृदयम् अस्ति, तेषाम् अध्यापनम् अस्माभिः करणीयं। नाम ये सामान्याः जनाः भवन्ति, ये प्रतियोगी परीक्षां न लिखन्ति, किन्तु ते गीतां पठितुम् इच्छन्ति तथा गीतां ज्ञातुम् इच्छन्ति। आयुर्वेदे कीदृशी दिनचर्या अस्माकं कृते लिखिता अस्ति, शैत्यकाले कीदृशी दिनचर्या भवेत्, ग्रीष्मकाले कीदृशी दिनचर्या भवेत्, वर्षाकाले कीदृशी दिनचर्या भवेत्। अष्टाङ्गहृदयं भवती पठितवती स्यात्, तत्र दिनचर्याध्यायः अस्ति एकं, किन्तु सर्वे न जानन्ति। पञ्चतन्त्रे तादृशी कथाः सन्ति, येषां याः कथाः पठित्वा अस्माकं जीवनं परिवर्तनं भवितुमर्हति, किन्तु सामान्याः न जानन्ति। अतः अस्माकं दायित्वम् अस्माकं साहित्ये, कथासाहित्ये अथवा नीतिसाहित्ये अथवा योगशास्त्रे, आयुर्वेदशास्त्रे सामान्यजनानाम् उपयोगी ये विषयाः सन्ति, ते समग्र देशे विदेशे सर्वे जानीयुः इति अस्माकं भावियोजना अस्ति। प्रतियोगिता परीक्षायाः अतिरिच्य ये सनातन संस्कृतिं ज्ञातुम् इच्छन्ति, तेषां कृते रामायणं पठितुम् इच्छन्ति, गीतां वा महाभारतं वा आयुर्वेदं वा, तेषां कृते कियत् समग्रं रामायणं न, रामायणे अपि कस्मिन् स्थाने समाजस्य कृते उपयोगी वस्तूनि सन्ति, तत्पूर्वम् अस्माभिः दैनिकजीवने यत् आवश्यकम् अस्ति तद् अवश्यमेव सत्यं। भवान् अनेकेषु छात्रेषु पाठयति, ते भवान् साक्षात् पाठयतु उत अन्तर्जालमाध्यमेन, ते सर्वे एव भवता समं संयुक्ताः जायमानाः सन्ति। भवान् तेभ्यः संस्कृतप्रेमिभ्यः छात्रेभ्यः उत अन्यवर्गेभ्यः अपि किं सन्देशं प्रदास्यति? ये संस्कृतं पठितवन्तः ते स्वाभिमानम् अनुभवन्ति इति, अस्माकं सौभाग्यं वयं संस्कृतं पठितवन्तः इति एकं तु प्रथमः सन्देशः। सः वो बोलते हैं ना कि गर्व से कहो हम हिंदू हैं,
तो गर्व से कहो हम संस्कृत पढ़े इति विचारः तेषां मनसि उत्पद्येत् इति अस्माकं प्रथमः प्रयासः भवति। यतो हि समग्र जीवने अथवा समग्र वाङ्मये संस्कृत वाङ्मयं सदृशम् अन्यद् वाङ्मयं नास्ति। अतः भवान् वेदस्य छात्रः, भवान् उपनिषद ब्राह्मण ग्रन्थान्, आरण्य ग्रन्थान्, योग आयुर्वेद साहित्यं व्याकरणम् इत्यादि सर्वं जानाति। अतः भवान् महान् इति भावना प्रथमम् अस्माकं मनसि आगच्छेत्। वयं भारतीयाः, वयं संस्कृतज्ञाः इत्यस्य स्वाभिमानः भवेत् अस्माकम्। अतः सर्वेषां संस्कृतछात्राणां कृते मम निवेदनम् अथवा एषः मम सन्देशः, भवान् गौरवशाली अस्ति, भवान् महान् अस्ति। महान् भाषायाः अध्येतारः वयम्, अस्माकं पूर्वजाः महान्तः आसन्, वयमपि महान्तः स्मः। संस्कृतभाषा अस्माकं कृते नाम वयं सौभाग्यशालिनः, अतः संस्कृतं पठितुम् अवसरः प्राप्तः। आमां तर्हि सगर्वम् अस्माभिः चिन्तनीयं यत् वयं संस्कृतज्ञाः, संस्कृतं पठनीयं, सनातनसंस्कृतेः संरक्षणं च करणीयम्। अस्तु महोदय, बहु शोभनं। महोदय बहुशः धन्यवादाः। नमः संस्कृताय। नमस्कारः महोदय। नमस्कारः। शोभनः संवादः नूनं समेषामपि शैक्षणिकयात्रा सहायकत्वेन अभिवर्धन्तां संस्कृताचार्याः। अस्तु, अधुना संस्कृतगंगा सम्बद्धायाः प्रस्तुतेः पश्चात् संस्कृतगंगायाम् अवगाहनार्थम् अग्रेसरामः संस्कृतसङ्गीतनिर्झरीं प्रति। संस्कृतस्य गंगा प्रवहति, देवोऽपि संस्कृतं कथयति। संस्कृतस्य गंगा प्रवहति, देवोऽपि संस्कृतं कथयति। प्रचारयन्तु देवभाषा, सदा वदन्तु पश्यन्तु यस्मानद्य सर्वभारती अकार्यति। संस्कृतस्य गंगा प्रवहति, देवोऽपि संस्कृतं कथयति। संस्कृतस्य गंगा प्रवहति, देवोऽपि संस्कृतं कथयति। संस्कृति संरक्षाय जीवने संस्कृतम् अनिवार्यम्। संस्कृतम् अनिवार्यम्, संस्कृतम् अनिवार्यम्। यतो हि संस्कृतेन यज्ञकर्म धर्म संभवम्, यतो हि संस्कृतेन यज्ञकर्म धर्म संभवम्। नमोस्तुते, नमोस्तुते। श्लाघ्या प्रस्तुतिः, श्लाघनीया च प्रस्तोत्रीणां संस्कृतनिष्ठा। सत्यमेव। वस्तुतः एतादृशीनां प्रस्तुतीनां कारणादपि संस्कृतं सर्वेभ्यः रोचते। दर्शकाः विनिवेद्यन्ते तत्र भवन्तः यत् प्रस्तुतिम् एताम् अथ एतम् अङ्कम् आलक्ष्य स्वकीयाः प्रतिक्रियाः अस्मभ्यं प्रदर्शितेषु संकेतेषु प्रेषयन्तु। भवतां प्रतिक्रियाः अस्माकम् उत्साहं वर्धयन्ति, अथ नूतनं किमपि साधयितुं परिष्कर्तुं वा विज्ञापयन्ति। भवतु, अधुना च कालः अस्ति अङ्कसमाप्तेः, तर्हि अत्र एव विरमामः। अथ च अग्रिमाङ्कस्य कथाक्रमं सज्जीकृत्य पुनरागन्तुं यामः। तावत् नमः सुरभारती समुपासकेभ्यः समेभ्यः। शास्त्र संरक्षाय जीवने संस्कृतम् अनिवार्यम्। संस्कृतम् अनिवार्यम्, संस्कृतम् अनिवार्यम्। यतो हि संस्कृतेन आत्मचिन्तनं हि संभवम्, यतो हि संस्कृतेन आत्मचिन्तनं हि संभवम्। नमोस्तुते, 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 नमोस्तुते। हे सुरभारती नमोस्तुते, हे सुरभारती नमोस्तुते। संस्कृतस्य गंगा प्रवहति,
देवोऽपि संस्कृतं कथयति